मामानुरूपं तपसो बलं च ते पराक्रमश्चात्र बलं च संयुगे न त्वां समासाद्य रणावमर्मदे मनश्रमं गच्छति निश्चितार्थं निहता किङ्करा सर्वे जम्बुमाली च राक्षसः अमाद्यपुत्रा वीराश्च पञ्चसेनाग्रयायिनः बलानि सुषुमृद्धानि शाश्वनागरदानि च सहोदरस्ते दयितकुमारेक्षश्च सुदितः न हि देष्वेव मे सारो यस्तव्यरिनिषूदन इतं हि दृष्ट्वा मदिमन्महद्बलं तवे प्रभावं च प्रक्रमं च त्वमात्मनश्चाभिसमीक्ष्य सारं कुरुष्व वेगं स्वबलानुरूपं बलावमर्तस्त्वयि सन्निगृष्टे यथा गदे साम्यति शान्तशत्रौ तथा समीक्ष्यात्मबलं परं च समारभस्वास्त्रविदां वरिष्ठः।